अथ पंचमोऽध्यायः सृष्टिवर्णन। नारद उवाच देवदेव नमस्तेस्तु भूतभावन पूर्वज तद्विजानीहि यज्ञानमात्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद् भवान् वेद भूतभव्य भवत्प्रभुः करामलकवरविश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकः सृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसे तानि न पराभावयन् स्वयम् आत्मशक्तिमवष्टभ्य ऊर्णनाभेरिवाक्लमः नाहं वेद परं ह्यस्मिन्नापरं न समं विभो नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः स भवान् चरद्घोरं यत्तपः सुसमाहितः तेन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथैमेदमहं बुद्धेऽनुशासितः ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितं यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत् त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्कोऽग्निर्यथा सोमो यथर्क्षगृहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ते जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षा पथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन्न चान्योऽर्थोऽस्ति तत्त्वतः नारायण परा वेदा देवा नारायणाङ्गजाः नारायण परा लोका नारायण परामखाः नारायण परो योगो नारायण परं तपः नारायण परं ज्ञानं नारायण परा गतिः तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजां सृष्टोऽमीक्षयैवाभिचोदितः सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एव भगवान् लिङ्गैस्त्रिभिरोभिरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्म स्वभावं च मायेषु मायया स्वया आत्मनिर्लिच्छया प्राप्तं विभुभूषुरुपददे कालाद् गुणव्यतिकरः परिणामः स्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् महतस्तु विकुर्वाणाद्रजः सत्तोपबृंहितात् तमः प्रधानस्त्वभवद्द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्विधा द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसादपि भूतादिर्विकुर्वाणाद्भून्नभः तस्य मात्रा गुणः शब्दो लिङ्गं यद्दृष्टदृश्ययोः नभसोऽथो विकुर्वाणाद्भूत्स्पर्शो गुणो नीलः परान्वयाच्छब्दमाश्च प्राण ओजः सहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः
उदपद्यत तेजो वैरूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणादासीदम्भोरसात्मकं रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणादम्भसो गन्धवान् भूत् परान्वयाद् रसस्पर्शशब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतो विश्वन्हीन्द्रोपेन्द्रमित्रकाः तैजसा तु विकुर्वाणादिन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तैजसो श्रोत्रं त्वघ्राणदृग्जिह्वाग्धोर्मेढ्राङ्घ्रिपायवः यदैते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदायतननिर्माणेन शेकुर्ब्रह्मवित्तमः तदा संहृत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं सश्रीजुर्हृदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्माद्दण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाहुवक्षः सहस्रननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वो वैश्यो भगवतः पदभ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पदभ्यां भुवरलोकोऽस्य नाभितः हृदा स्वरलोक उरसा महदलोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकः स्तनद्वयात् मूर्धभिः सत्यलोकस्थो ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लिप्तमूरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पदभ्यां भुवरलोकोऽस्य नाभितः स्वरलोकः कल्पितो मूर्धना इति वा लोककल्पना। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पंचमोत्सवः। श्रीकृष्णार्पणमस्तु।